गोपालस्य उपायः। गविपुरग्रामे गोपालः नाम कश्चित् बुद्धिमान् युवकः आसीत्। तस्य एकं वैशिष्ट्यम् आसीत् यत् यः कोऽपि तं वञ्चयति चेत् सः वञ्चकेन आश्रितम् उपायम् एव आश्रित्य तं वञ्चयति स्म। अथ कदाचित् अनन्तरामशास्त्री नाम पुरोहितः नागराजस्य गृहे अनन्तव्रतं कारितवान्। व्रतसमापनानन्तरं नागराजः पुरोहितस्य कृते पाकवस्तूनि दत्त्वा सपादरूप्यकमितया दक्षिणया युक्तं ताम्बूलं च दत्त्वा नमस्कृतवान्। अल्पां दक्षिणां दृष्ट्वा अनन्तरामशास्त्री खेदमिश्रितेन स्वरेण, नागराजवर्य, 10 रूप्यकाणि दीयन्ते चेत् गोदानस्य यत् फलं तत् प्राप्यते भवता। एतादृशी अल्पा दक्षिणा तु फलदायिनी न। प्रसिद्धस्य वणिजः भवतः स्तरानुगुणा अपि न इति उक्तवान्। तदा नागराजः हसन्, शास्त्रिवर्य, पितामहस्य कालात् एव मम गृहे व्रताचरणं प्रचलति। प्रतिवर्षम् अपि सा एव पूजा, सा एव कथा। अतः दक्षिणा अपि पूर्वं यावती दीयते स्म तावती एव दत्ता मया। परम्परागतः क्रमः एव मया अनुसृतः दक्षिणादाने अपि इति उक्तवान्। प्रतिवचनं किमपि वक्तुम् अशक्नुवन् अनन्तरामशास्त्री मौनं स्वगृहं प्रति प्रस्थितवान्। एवं गमनसमये स्वस्य गृहस्य पुरतः उपविष्टः गोपालः तं दृष्टवान्। सः चिन्ताक्रान्तम् अनन्तरामशास्त्रिणं दृष्ट्वा समीपम् आगत्य, कुतः आगमनम् आर्यस्य इति पृष्टवान्। नागराजश्रेष्ठनः गृहं गत्वा अनन्तव्रतं कारयित्वा आगच्छन् अस्मि भोः इति निरुत्साहेन खेदमिश्रितेन स्वरेण उक्तवान् अनन्तरामशास्त्री। शास्त्रिणः मुखस्य म्लानतां, वचनस्य निरुत्साहतां च दृष्ट्वा पृष्टवान् गोपालः, नागराजश्रेष्ठी तु येषु दिनेषु प्रभूतं लाभं सम्पादयन् अस्ति, तथापि पर्याप्तमात्रेण दक्षिणां न दत्तवान् वा सः इति। स तु कृपणचक्रवर्ती इति वदन् अनन्तरामशास्त्री नागराजश्रेष्ठिना अल्पा दक्षिणा दत्ता यत् तत् निवेद्य तेन यत् उक्तं तदपि निवेदितवान्। सर्वं श्रुत्वा गोपालः उच्चैः हसन्, पारम्पर्यप्रेमी सः स्वस्य पितामहस्य काले यत् मूल्यम् आसीत् तेन एव मूल्येन वस्तूनां विक्रयणं तु न करोति किल। पूर्वजानां काले सपादैक्यरूपकेण गोणीपरिमितः तण्डुलः प्राप्यते स्म। तावतः एव तण्डुलस्य मूल्यम् इदानीं 100 रूप्यकाणि। भवतः पूर्वजाः सम्पादैकरूप्यकदक्षिणां प्राप्य अनन्तव्रतं कारितवन्तः आसन् इति तु सत्यम् एव, किन्तु इदानीं कालः परिवृत्तः अस्ति। एषः अंशः उपायेन ज्ञापनीयः, अतः भवता एवं करणीयम् इति वदन् अनन्तरामशास्त्रिणम् एकम् उपायम् उक्तवान्। पुरोहितः सन्तोषेण तस्मिन् दिने एव सायङ्काले नागराजस्य आपणं गत्वा तण्डुलं स्वीकृत्य सपादैकरूप्यकं दत्तवान्। एतत् दृष्ट्वा नागराजः आश्चर्येण, एतत् किम् इति पृष्टवान्। तदा पुरोहितः, अये श्रेष्ठवर्य, पारम्पर्येण अनन्तव्रतं कारयता भवता तावती एव दक्षिणा दत्ता यावती दक्षिणा पूर्वजैः दीयते स्म। अतः अहम् अपि पारम्पर्यम् अनुसरन् पितामहादिभिः सपादैकरूप्यकमूल्येन यावन् तण्डुलः नीयते स्म तावन्तम् एव तण्डुलं नयन् अस्मि इति उक्तवान्। प्रवर्तमानं वार्तालापं श्रुत्वा तत्र विद्यमानाः सर्वे जनाः हसितवन्तः। नागराजः लज्जया शिरः अवनमितवान्।
एतत् सर्वं गोपालस्य एव बुद्धिमत्ततायाः फलम् इति ग्रामजनाः सर्वे ज्ञातवन्तः। ततः आरभ्य ते गोपालं महाबुद्धिमन्तं व्यवहारकुशलं च भावितवन्तः। जनाः बहवः तस्य मुखस्तुतिम् अपि कुर्वन्ति स्म। तत् श्रुत्वा गोपालः वदति स्म, ये अस्मान् वञ्चयन्ति ते अपि उपायेन वञ्चनीयाः। शठं प्रति शाष्ठ्यम् एव आचरणीयम्। तदर्थं महत् कौशल्यम् अपेक्षितम्। अहं तु मम मत्यनुगुणं व्यवहृतवान्, किञ्चित् साफल्यं च प्राप्तवान्। एतद्विषये अहं सुनिपुणः इति न। अनुभवबलात् चिन्तनबलात् च यत्किञ्चित् करोमि तावत् एव इति। अथ कदाचित् शारदा नाम काचित् विधवा द्वाभ्यां पुत्रीभ्यां सह गविपुरम् आगतवती। पत्युः मरणानन्तरं स्वस्य अग्रजस्य गृहे आसीत् सा। परन्तु प्रजावती वराकाः निर्गतिकाः सर्वे अत्र आगत्य भोजनं कुर्वन्ति इति सर्वदा कटुवचनैः तां निन्दति स्म। तानि वचनानि श्रोतुम् अशक्ता सा स्वपुत्रीभ्यां सह गविपुरम् आगत्य एकस्मिन् भाटकगृहे वासं कुर्वती एकं लघु उपहारमन्दिरम् आरब्धवती। तं ग्रामं परितः ये जनाः वसन्ति स्म ते सर्वे यदा विपणिम् आगच्छन्ति स्म तदा एतस्याः उपहारमन्दिरे एव भोजनादिकं कृत्वा गच्छन्ति स्म। गविपुरे एव कृष्णनामकस्य कस्यचित् उपहारगृहम् अपि आसीत्। शारदायाः उपहारगृहस्य कारणात् कृष्णस्य ग्राहकाः न्यूनाः अभवन्। एतस्मात् खिन्नः सः द्वयोः दुष्टयोः कृते धनं दत्त्वा तस्याः उपहारगृहस्य अपख्यातिः करणीया इति उक्त्वा प्रेषितवान्। तौ द्वौ अपि तस्याः उपहारगृहम् आगतवन्तौ। खादनसमये आनीतं तैलफलं व्यञ्जने सारे च स्थापयित्वा, एतत् किम्? अन्नस्य विक्रयणमेव पापकार्यम्। एवं स्थिते भोजने तैलपः अपि अस्ति। एतादृशं भोजनं सज्जीक्रियते चेत् भवती रौरवनरकं गमिष्यति इति उच्चैः कोलाहलं कृत्वा ततः गतवन्तौ। एतस्मात् प्रकरणात् तत्र ये भोजनं कुर्वन्तः आसन् ते सर्वे शारदां सम्यक् तर्जितवन्तः। तदनन्तरम् अपि कृष्णः दुष्टान् प्रेषयित्वा तस्याः उपहारगृहे द्वित्रवारं कोलाहलं कारितवान्। एकस्मिन् दिने तत्र अन्ये अस्थिखण्डाः दृश्यन्ते स्म। अपरस्मिन् दिने शाकाहारे मांसस्य खण्डाः, मीनखण्डाः वा दृश्यन्ते स्म। अतः तत् उपहारगृहं प्रति आगन्तॄणां संख्या न्यूना जाता। ये मां द्विषन्ति ते एव एतत् सर्वं कारयन्तः सन्ति इति शारदा चिन्तितवती। अन्ते गोपालस्य समीपं गत्वा प्रवृत्तं सर्वं निवेद्य किमपि परिहारं सूचयतु कृपया इति प्रार्थितवती सा। सर्वं श्रुत्वा क्षणकालं विचिन्त्य गोपालः भिक्षुकः एव यथा शत्रुः तथैव वणिजः वणिक् एव शत्रुः। कृष्णस्य दुर्बुद्धिः एव एतस्य कारणं स्यात्। सः एव एतादृशं कार्यं कारयन् अस्ति इति निर्णीय शारदाम् उद्दिश्य, भवती एकं कार्यं करोतु। पुरातनमण्डपे रुद्रः नाम कश्चन तरुणः वसति। सः महान् बलशाली, किन्तु सः अनाथः। अन्येषां गृहेषु कार्यं कृत्वा जीवनं यापयति सः। भवती तस्मै किञ्चित् धनं, योग्यं भोजनं च ददातु। सः भवत्याः रक्षकः भविष्यति इति सूचितवान्। एतत् अङ्गीकृत्य शारदा रुद्रस्य समीपं गत्वा, मम पुत्रः नास्ति, अतः सर्वे माम् उपहसन्ति। दुष्टजनाः मम उपहारगृहस्य अपख्यातिं कुर्वन्तः सन्ति अपि। सज्जीकृते पाकपदार्थे मलिनवस्तूनि आनीय स्थापयन्ति ते। भवान् मया सह आगच्छतु। विना शुल्कं भोजनम्, अल्पं धनं च दास्यामि भवते
इति उक्तवती। रुद्रः प्रथमं शारदायाः वचनं न श्रुतवान् न वा विश्वसितवान्, किन्तु अनन्तरकाले एषः गोपालेन सूचितः उपायः इति यदा सा ज्ञातवान् तदा अत्र मम किमपि आनुकूल्यं स्यात् इति चिन्तयित्वा शारदायाः प्रस्तावम् अङ्गीकृतवान् सः। अनन्तरं रुद्रः शारदायाः गृहे वासम् आरब्धवान्। तत्र भोजनं कुर्वन् कार्ये अपि साहाय्यं करोति स्म सः। शारदायाः ज्येष्ठा पुत्री सुगुणा सुन्दरी आसीत्। रुद्रः तस्याम् अनुरक्तः जातः, सा अपि तम् इष्टवती। अनाथः अहं शारदायाः रक्षकः भवामि चेत् अग्रे कदाचित् तस्याः जामाता भवेयम्। एतत् सर्वं विचिन्त्य एव गोपालः मम अत्र आनयनं सूचितवान् स्यात् इति चिन्तितवान् रुद्रः। कानिचन दिनानि अतीतानि। अथ कदाचित् दुष्टाः यथा पूर्वम् आगत्य शारदायाः उपहारगृहे व्यञ्जने शिलाखण्डान् स्थापयित्वा कोलाहलम् आरब्धवन्तः। सर्वं पश्यन् स्थितः रुद्रः तान् गृहीत्वा सम्यक् ताडितवान्, उक्तवान् च, एतादृशं द्रोहकार्यं कर्तुं कः भवतः प्रेषितवान्? सत्यं वदन्तु, नो चेत् भवतां चर्म निष्कासयिष्यामि इति। रुद्रस्य कोपयुक्तं वचनं श्रुत्वा व्यवहारं च दृष्ट्वा भीताः ते अस्मान् कृष्णः प्रेषितवान् इति वस्तुस्थितिम् उक्तवन्तः। तत्क्षणे एव विद्यमानेषु केचन ज्येष्ठाः कृष्णं गोपालस्य समीपं नीतवन्तः। गोपालस्य विचारणात् पूर्वमेव कृष्णः रुदन्, गोपालवर्य, रुद्रः शारदायाः उपहारगृहे कार्यं करोति यत् तत्र भवान् एव कारणीभूतः इति इदानीम् अहं ज्ञातवान्। मम वाणिज्ये आयः न्यूनः जातः। एतस्मात् कारणात् द्वेषेण अहमेव तान् दुष्टान् प्रेषितवान्। भवान् एतदर्थं यत्किमपि दण्डनं ददातु, अहं स्वीकर्तुं सिद्धः अस्मि इति उक्तवान्। तदा कृष्णः, दण्डनं दातुम् अहं ग्रामाधिकारी न। एकं विषयं जानातु, अन्येषाम् अपकारः क्रियते चेत् देवः अपि क्षमां न करोति। वयम् अन्येषां शुभम् इच्छामः चेत् अस्माकम् अपि शुभं भवति। इदानीं जातं सर्वं दृष्ट्वा ग्रामजनाः भवन्तं दुष्टजनेषु अन्यतमं वदिष्यन्ति। तत्कारणतः इदानीं यः लाभः भवता प्राप्यमाणः अस्ति सः अपि इतः परं न भवेत् भवतः। येषा हानेः आपत्तिः निवारणीया चेत् मया यथा उच्यते तथा करोतु भवान्। शारदायाः द्वितीयां पुत्रीं भवतः पुत्राय आनयतु। जनानां मध्ये ये कार्यं कुर्वन्ति तैः कथम् अपायाः सम्मुखीकरणीयाः भवन्ति इत्यंशं ज्ञापयितुम् एव एतादृशं कार्यम् अहं कृतवान् इति तां वदतु। अनन्तरं सर्वं शुभं भविष्यति इति उक्तवान्। कृष्णः गोपालस्य विचारानुगुणं कार्यं कृतवान्। गोपालस्य उपायस्य परिणामतः विना व्ययेन क्षमेण च शारदायाः द्वयोः पुत्र्योः विवाहः सम्पन्नः। रुद्रः प्रथमां पुत्रीं परिणीतवान्। तस्याः साहाय्येन उपहारगृहस्य कार्यं निर्वहन् शारदायै सम्पूर्णविश्रान्तिं दत्तवान् सः। कृष्णस्य अपि स्नुषा आगता, तथैव मानः अपि रक्षितः अभवत्। एतस्य सर्वस्य कारणं गोपालस्य उपायः एव इति वदन्तः ग्रामजनाः गोपालं बहुधा श्लाघितवन्तः। कथा समाप्ता।